निर्विकल्पाय निरञ्जनाय त्वं ब्रह्मा त्वं विष्णु त्वं महेश्वराय त्वं सर्वलोकपालकाय नमः। जगदीश्वराय परमात्मा परमतत्त्व परमनिरञ्जनाय सच्चिदानन्द विग्रहाय इदं श्री गणपति देवताय पूजा करोमि। सर्वशुभमङ्गलदायकाय एतद् ग्रामात् सर्वबहुमङ्गलाब्धे सकल विघ्न विनाशनार्थी श्री भगवते वासुदेव पदारविन्दं श्री चरणारविन्दे परिपन्न सकल विघ्न विनाशनाय शुभं भवतु, शुभं भवतु, शुभाय भवतु। खर्वं स्थूलतनुं गजेन्द्रवदलम्बोदरं सुन्दरं प्रसन्दनमदगदामदुग्धालोलगन्नस्थलदन्ताघातवितारितारिरुधिरं सिन्दुरं शुभाकर वन्दे सलसितासुता गणपति सिद्धिप्रदकामदम्। ॐ सर्वमङ्गल्यमङ्गल्यवरदं सुमनां सर्वकर्मणे कारयति अभिवृतादि सहस्राश्री सर्वाभिघ्नविनाशनाय गणाधिपते नमः। अपवित्रपवित्रवाः सर्वस्थानगतविवाह सहस्रेणिता पुण्डरितकक्ष सभागन्त्रसिद्धिः पापं पुण्डरसिद्ध पापं पापकर्माः पापात्मा पापसंभवाः त्राहि मा पुनर्गाभ्यो सर्व पाप हर हरि सर्वक्लेश हर हरि सर्वदुःख हर हरि। गोत्र एदं श्री नुआबलिग्रामस्य शुक्रनिमुत्रस्य श्रीमान् तुफान दासस्य एतत् ग्रामर आबाल्यवृद्धवनिताः बहुमङ्गलविधानपूर्वकः समस्तଙ୍କ आश्वारोग्य कामना, सर्वविघ्न विनाशक कामना, ग्रामर मङ्गल कामना, विश्वर मङ्गल कामना सहित श्री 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 गणपति देवताय पूजा कर्मे हैं। इदं अच्छिद्र वस्तु तस्य श्री तुफान दासस्य एतद् ग्रामस्य भक्तानां दुरित कामाभीष्ट फलसिद्धार्थी इदं वटुग्रहण विनियोग त्वं बिन्दं त्वं समं त्वं प्रजापति त्वं परमात्मने नमः। विष्णु ध्यायेति ऊं अत शिवसमस्यामं पद्माङ्घपितवाससे कदममालिनं कृष्णं ध्यायते नास्ति दुर्गतिः, कृष्णं ध्यायते नास्ति दुर्गतिः। चन्दन महापुण्य पवित्र पावनासने आपदा हरते लक्ष्मीं वसति सर्वदाय नमः। श्री शुभं भवतु। अयम् आरम्भाय नमः। कर्मं शुभाय भवन्तु। अयम् आरम्भक्रमं शुभाय भवन्तु। अयम् आरम्भक्रमं शुभाय भवन्तु। सर्वमङ्गलमङ्गले वरदं सुनारायण नमस्कृतं सर्वकर्माणि कारते विनाशनाय गणाधिपतये नमः। भगवान् वासुदेवाय नमः। नारायण देव नमस्कार ग्रहण गुरुजाति जलसूचनाय जलमेनिर्वाय धीमहि तन्न जलप्रजाति जलमेनिर्वाय धीमहि तन्न जलप्रजातिं भूर्भस्वः तस्य हेतुर्वरं भगवद्वेस्य धीमहि धियो जानां प्रचोदयात् भूर्भुवस्वः धीमहि धियो जानाः तस्य हेतुर्वरं भगवद्वेस्य धीमहि धियो जानाः प्रचोदयात्। प्रकाश महाज्योति सर्वत्र ज्योति हृदय प्रतिगुरुताय नमः। हृदय प्रचलनाय नमः। सर्वशुभमङ्गलनाथार्थि देवं स्वाहा दीपधाराय नमः। प्रतिष्ठन्ते भूता भुवनसुताः देवागाय नमः। देवन्दे भूताः भुवनसुता सरीसृपा राक्षसः वेतालसः उपसृप्ते तस्य पूजास्थानमाश्रितः श्री शिवागाय नमः। विष्णागाय नमः। एतं श्री अपसर्पतुषेः महाविष्णुं जलदं सर्वमुखं भीषणभद्रं मूर्तमूर्तनमाम्यहं महाविष्णुं। ज्वलन्तं सर्वोदं। ऋतुपिशाचादिभयं मन्त्रादिभयो विनाशनाय नमः। ॐ भूर्भुवः तत्सवितुर्वरेण्यं धियो यो नः प्रचोदयात्। श्री विष्णु नारायण कृष्ण नवनीतचोराय नन्दकुमाराय नमः। श्रीः हिरण्मयाय नमः। नरसिंहाय नरहरि भगवते वासुदेवाय नमः। उग्रविरवः विष्णु जलतः सर्वतोमुखानुस्यभीषणभद्रमूर्तमूर्तमाव्यहं तस्याः नमः। ॐ आसनमन्त्रेषु गिरिपृष्ठाऋषेः शीतलछन्दाः श्रीकुर्मदवता आसने विनिजोः इति आसनसति आसनपुष्पघेविति आसन हस्तासनाय नमः। कमलासनाय नमः। अष्टदलपद्मं चिन्तयन्तं श्रीदिवाय मणिमण्डपाय रत्नसिंहासनाय कल्पवृक्षाय नमः। लं ह्रीं क्लीं अन्तराय नमः। पूर्वे नन्दाय नमः। सुनन्दाय नमः। चण्डाय नमः। प्रसन्नाय नमः। बलाय नमः। प्रबलाय नमः। भावि गुरुभ्यो नमः। परमं गुरुभ्यो नमः। परापर गुरुभ्यो नमः। परमेष्टि गुरुभ्यो नमः। ज्ञानाय नमः। वराय धर्माय नमः। गुरुमाय नमः। शङ्कराय नमः। नारायण नमः। चतुरस्वराय नमः। पासनाय नमः। अंकुशाय मृगाणाय कुढराय धर्माय नमः। दक्षिणे गणपति नमः। पृष्ठक्षेत्रपालाय नमः। अग्रे नमः। ऊर्ध्वे ब्रह्मणे नमः। अधनन्दाय नमः। श्री स्वाहा परमात्मनारायण शिखाय वसुले दश नारायण भवसामृतनारायण ओम अष्टादशाखिरफलं त्रिशिवनारदगायत्री छन्दा श्रीकृष्ण परमात्मा ओम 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 एकविंशवारंकाराय उच्चारण महापापनाशनं अंगुष्ठाभ्यो नमः। ओम अंगुष्ठाभ्यो नमः। ओम तर्जनं स्वाहा। ओम कनिष्ठाभ्यं श्री मध्यमाव श्री गणेशानामिकाभ्यं करतलवृष्टाभ्यमस्त्राभिषन्धे सदा सविद्रवन्नळमध्य वर्तनारायण सरसजा सन्निविष्टिगौरं मकरवर्णळानि हरिर्मवृतः संघसकरितवदनं ब्रह्मण्यदेवाय गोब्राह्मणे हिताय जगदिताय कृष्णाय गोविन्दाय गोविन्दवल्लभाय नमः। प्रथमतः सर्वदेवताय वन्दिताय नमः। श्रीमान् महागणपति नमः। वाणी हिरण्यगर्भ लक्ष्मीनारायणाय नमः। उमा महेश्वरा गणसीतारमचन्द्र श्रीराधा कृष्णाय नमः। ब्रह्मा विष्णु महेश्वरं जगन्नाथ बलभद्र सुभद्राय नमः। आदिशक्ति पराशक्ति मूलशक्ति नमः। ब्रह्मा शक्ति विष्णु शक्ति शिवशक्ति नमः। प्रभुजनमातृकाय नमः। परमपुरुष परमात्मन आत्मदेवताभ्य नमः। कुलदेवताभ्य नमः। स्थानदेवताभ्य वास्तुदेवताभ्य दुर्गाधर्ममातानं गौरजादेवस्थान नमः। अनन्तादेवस्थनाकुलाय नमः। दुर्गे दुर्गजनाशन दुर्गाय मंगलमय सर्वना कालिकादिदसंहर्जाय नमः। लक्ष्मी कमलाय नमः। अग्निदेवताय वायुदेवताभ्योः रविवाहग्राय नमः। चन्द्रवाहग्राय नमः। मंगलवाहग्राय नमः। बुधवाहग्राय नमः। बृहस्पतिवाहग्राय शुक्रवाहग्राय नमः। शनिश्चरवाहग्राय नमः। राहुवाहग्राय केतुवाहग्राय नमः। सर्वे कुर्वन्तमङ्गलं गरुडाय नमः। हनुमन्ताय नमः। सुदर्शनाय नमः। जख्या नमः। गन्धर्वाय नमः। प्रसन्न वैतलिके नमः। सदाशिव नमः। अप्सराय नमः। सर्वदेवाय नमः। सर्वदेवे नमः। सर्वे ब्रह्मणे सर्वऋषभे नमः। भगवते वासुदेवाय परं ब्रह्म श्री श्री महागणपते नमः। इदं श्री सुकर्णोत्तरी श्रीमान तुफान दासस्य सदारास कुटुंबान सकल परिवार ग्रामवासी आवल्लवृद्धवनिता सर्व विद्या बुद्धि ज्ञान फल प्राप्त्यर्थी श्री भगवते वासुदेवाय श्री गणपति देवताभ्यो पूजा कर्मे विष्णोः सर्वदेवा शांति। सर्वप्रथमे श्री गणपति तत्वदायन पूजा कर्मे मंगलाष्टक पठनं सर्वशुभ मंगलदायक नमः। ओम मंगलम भगवान विष्णु मंगलम मधुसूदनं। मङ्गलाः पुनर्गाख्यो मङ्गलं गरुडाध्वजाः। माधव माधव विष्णु माधव माधव हरि स्मरति साधव नित्यं सर्वकार्येषु माधवम्। श्रीमाद् विष्णु हरि हरो वायुर्महेन्द्रो नलं चन्द्रो भास्कर विदवाळ वरुण धर्माधिबालग्रहाः प्रत्मनानला कुबेरः सुरगणश्चिन्तामणिः कौस्तुभाः स्वामी शक्तिधरस्तु लङ्गलं धराः कुर्वन्तु ते मङ्गलम्। धेनुर्वत्सा प्रयुक्ता वृषभशत्रुगादुघिणावर्तवह्नि हृदिभ्यस्त्रीवर्णकम्भं द्विजानर्पगणिकाः पुष्पमालपदकाः सद्यवांसगृहतं पादधिमधुरसतं काञ्चनं शुक्लधान्यम्।